उत्क्रामन्तम् स्थितं वापे भुञ्जानं वा गुणान्वितम् विमूढानानुपश्यन्ते वे पश्यन्ति ज्ञानचक्षुषः उत्क्रामन्तं स्थितम् वा अपि भुञ्जानम् वा गुण अन्वितं विमूढाः न अनुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः उत्क्रामन्तं स्थितं वापि उत्क्राम भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः पश्यन्ति ज्ञानचक्षुषः उत्क्रामन्तम् स्थितम् वापि भुञ्जानम् वा गुणात्वितम् उत्क्रामन्तम् स्थितम् वापि भुञ्जानम् वा पश्यन्ति ज्ञानचक्षुषः उत्क्रामन्तम् स्थितम् वापि भुञ्जानम् वा गुणात्वितम् पश्यन्ति ज्ञानचक्षुषः उत्क्रामन्तम् स्थितम् <गी इत्काँण> वापि भुञ्जानम् ूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः